ॐ अस्य श्रीपुरुषोत्तमसहस्रनामस्तोत्रम् विनियोगः पुराणपुरुषो विष्णुः पुरुषोत्तम उच्यते। नाम्नां सहस्रं वक्ष्यामि तस्य भागवतो धृतम्। यस्य प्रसादाद् वागीशाः प्रजेशा विभवोन्नताः क्षुद्रापि भवन्त्याशु श्रीकृष्णन् तन्नतोऽस्म्यहम्। अनन्ता एव कृष्णस्य लीला नाम प्रवर्तिकाः उक्ता भागवते गूढाः प्रकटा अपि कुत्रचित्। अतस्तानि प्रवक्ष्यामि नामानि मुरवैरिणः। सहस्रैस्तु पठितैः पठितं स्याच्छुकामृतम्। कृष्णनामसहस्रस्य ऋषिरग्निर्निरूपितः। गायत्री च तथा छन्दो देवता पुरुषोत्तमः। विनियोगः समस्तेषु पुरुषार्थेषु वैमतः। बीजं भक्तप्रियशक्तिः सत्यवागुच्यते हरिः। भक्तोद्धरणयत्नस्तु मन्त्रोऽत्र परमो मतः। अवतारितभक्तांशः कीलकं परिकीर्तितम्। अस्त्रं सर्वसमर्थश्च गोविन्दः कवचं मतम्। पुरुषो ध्यानमत्रोक्तं सिद्धिशरण संस्मृतिः। प्रथमस्कन्धीयनामानि अधिकारलीला। श्रीकृष्णः सच्चिदानन्दो नित्यलीला विनोदकृत्। सर्वागमविनोदी च लक्ष्मीशः पुरुषोत्तमः। आदिकालः सर्वकालः कालात्मा माययावृतः। भक्तोद्धारप्रयत्नात्मा जगत्कर्ता जगन्मयः। नामलीला परो विष्णुर्व्यासात्मा शुकमोक्षदः। व्यापि वैकुण्ठदाता च श्रीमद्भागवतागमः। शुकवागमृताब्धीन्दुशौनकाद्यखिलेष्टदः। भक्तिप्रवर्तकस्त्राता व्यासचिन्ताविनाशकः। सर्वसिद्धान्तवागात्मा नारदाद्यखिलेष्टदः। अन्तरात्मा ध्यानगम्यो भक्तिरत्नप्रदायकः। मुक्तोपसृप्यः पूर्णात्मा मुक्तानां रतिवर्धनः। भक्तकार्यैकनिरतो द्रव्यस्त्रविनिवारकः। भक्तस्मयप्रणीता च भक्तवाक्परिपालकः। ब्रह्मण्यदेवो धर्मात्मा भक्तानां च परीक्षकः।
आसन्नहितकर्ता च मायाहितकरः प्रभुः उत्तराप्राणदाता च ब्रह्मास्त्रविनिवारकः सर्वतः पाण्डवपतिः परीक्षिच्छुद्धिकारणम् गूढात्मा सर्ववेदेषु भक्तैकहृदयङ्गमः कुन्तीस्तुत्यः प्रसन्नात्मा परमाद्भुतकार्यकृत् भीष्ममुक्तिप्रदः स्वामी भक्तमोहनिवारकः सर्वावस्थासु संसेव्यः समः सुखहितप्रदः कृतकृत्यः सर्वसाक्षी भक्तः श्रीरतिवर्धनः सर्वसौभाग्यनिलयः परमाश्चर्यरूपधृक् अनन्यपुरुषः स्वामी द्वारकाभाग्यभाजनम् बीजसंस्कारकर्ता च परीक्षिज्ञानपोषकः सर्वत्र पूर्णगुणकः सर्वभूषणभूषितः सर्वलक्षणदाता च धृतराष्ट्रविमुक्तिदः सन्मार्गरक्षको नित्यं विदुरप्रीतिपूरकः लीलाव्यामोहकर्ता च कालधर्मप्रवर्तकः पाण्डवानां मोक्षदाता परीक्षिद्भाग्यवर्धनः कलिनिग्रहकर्ता च धर्मादीनाय च पोषकः सत्सङ्गज्ञानहेतुश्च श्रीभागवतकारणम्। द्वितीयस्कन्धीयनामानि ज्ञानसाधनलीला प्राकृतादृष्टमार्गश्च श्रोतव्यः सकलागमैः कीर्तितव्यः शुद्धभावैः स्मर्तव्यश्चात्मवित्तमैः अनेकमार्गकर्ता च नानाविधगतिप्रदः पुरुषः सकलाधारः सत्त्वैकनिलयात्मभूः सर्वध्येयो योगगम्यो भक्तिग्राह्यः सुरप्रियः जन्मादिसार्थककृतिर्लीलाकर्ता पतिः सताम् आदिकर्ता तत्त्वकर्ता सर्वकर्ता विशारदः नानावतारकर्ता च ब्रह्माविर्भावकारणम् दशलीलाविनोदी च नानासृष्टिप्रवर्तकः अनेककल्पकर्ता च सर्वदोषविवर्जितः। तृतीयस्कन्धीयनामानि सर्गलीला वैराग्यहेतुस्तीर्थात्मा सर्वतीर्थफलप्रदः तीर्थशुद्धैकनिलयः स्वमार्गपरिपोषकः तीर्थकीर्तिर्भक्तगम्यो भक्तानुशयकार्यकृत् भक्ततुल्यः सर्वतुल्यः स्वेच्छा सर्वप्रवर्तकः गुणातीतो नवद्यात्मा सर्गलीला प्रवर्तकः साक्षात् सर्वजगत्कर्ता महदादिप्रवर्तकः
माया प्रवर्तकः साक्षी मायारतिविवर्धनः आकाशात्मा चतुर्मूर्तिश्चतुर्धा भूतभावनः रजः प्रवर्तको ब्रह्मा मरीच्यादिपितामहः वेदकर्ता यज्ञकर्ता सर्वकर्तामितात्मकः अनेकसृष्टिकर्ता च दशधा सृष्टिकारकः यज्ञाङ्गो यज्ञवाराहो भूधरो भूमिपालकः सेतुर्विधरणो जैत्रो हिरण्याक्षान्तकसुरः दितिकश्यपकामैकहेतुसृष्टिप्रवर्तकः देवाभयप्रदाता च वैकुण्ठाधिपतिर्महान् सर्वगर्वप्रहारी च सनकाद्यखिलार्थदः सर्वाश्वासनकर्ता च भक्ततुल्याहवप्रदः काललक्षणहेतुश्च सर्वार्थज्ञापकः परः भक्तोन्नतिकरः सर्वप्रकारसुखदायकः नानायुद्धप्रहरणो ब्रह्मा शापविमोचकः पुष्टिसर्गप्रणीता च गुणसृष्टिप्रवर्तकः कर्दमीष्टप्रदाता च देवहूत्यखिलार्थदः शुक्लनारायणः सत्यः कालधर्मप्रवर्तकः ज्ञानावतारः शान्तात्मा कपिलः कालनाशकः त्रिगुणाधिपतिः साङ्ख्यशास्त्रकर्ता विशारदः सर्गदूषणहारी च पुष्टिमोक्षप्रवर्तकः लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः भक्तिसिद्धान्तवक्ता च सगुणज्ञानदीपकः आत्मप्रदः पूर्णकामो योगात्मा योगभावितः जीवन्मुक्तिप्रदः श्रीमान् श्रद्धाभक्तिप्रवर्तकः कालसामर्थ्यदाता च कालदोषनिवारकः गर्भोत्तमज्ञानदाता कर्ममार्गनियामकः सर्वमार्गनिराकर्ता भक्तिमार्गैकपोषकः सिद्धिहेतुः सर्वहेतुः सर्वाश्चर्यैककारणम् चेतनाचेतनपतिः समुद्रपरिपूजितः साङ्ख्याचार्यस्तुतः सिद्धपूजितः सर्वपूजितः चतुर्थस्कन्धीयनामानि विसर्गलीला विसर्गकर्ता सर्वेशः कोटिसूर्यसमप्रभः अनन्तगुणगम्भीरो महापुरुषपूजितः अनन्तसुखदाता च ब्रह्मकोटिप्रजापतिः सुधाकोटिस्वास्थ्यहेतुः कामधुक्कोटिकामदः
समुद्रकोटिगम्भीरस्तीर्थकोटिसमन्वयः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो वायुकोटिमहाबलः कोटीन्दुजगदानन्दी शिवकोटिप्रसादकृत् सर्वसद्गुणमाहात्म्यः सर्वसद्गुणभाजनम् मन्वादिप्रेरको धर्मो यज्ञनारायणः परः आकूतिसूनुर्देवेन्द्रो रुचिजन्माभयप्रदः दक्षिणापतिरोजस्वी क्रियाशक्तिः परायणः दत्तात्रेयो योगपतियोगमार्गप्रवर्तकः अनसूया गर्भरत्नमृषिवंशविवर्धनः गुणत्रयविभागज्ञश्चतुर्वर्गविशारदः नारायणो धर्मसूनुर्मूर्तिपुण्ययशस्करः सहस्रकवचच्छेदी तपःसारो नरप्रियः विश्वानन्दप्रदः कर्म साक्षी भारतपूजितः अनन्ताद्भुतमाहात्म्यो बदरीस्थानभूषणम् जितकामो जितक्रोधो जितसङ्गो जितेन्द्रियः उर्वशी प्रभवः स्वर्गसुखदायी स्थितिप्रदः अमानी मानदो गोप्ता भगवच्छास्त्रबोधकः ब्रह्मादिवन्द्यो हंसः श्रीर्मायावैभवकारणम् विविधानन्तसर्गात्मा विश्वपूरणतत्परः यज्ञजीवनहेतुश्च यज्ञस्वामीष्टबोधकः नानासिद्धान्तगम्यश्च सप्ततन्तुश्च षड्गुणः प्रतिसर्गजगत्कर्ता नानालीलाविशारदः ध्रुवप्रियो ध्रुवस्वामी चिन्तिताधिकदायकः दुर्लभानन्तफलदो दयानिधिरमित्रः अङ्गस्वामी कृपासारो वैन्यो भूमिनियामकः भूमिदोग्धा प्रजा प्राणपालनैकपरायणः यशोदाता ज्ञानदाता सर्वधर्मप्रदर्शकः पुरञ्जनो जगन्मित्रं विसर्गान्तप्रदर्शकः प्रचेतसां पतिश्चित्तभक्तिहेतुर्जनार्दनः पञ्चमस्कन्धीयनामानि स्थानलीला स्मृतिहेतुब्रह्मभावसायुज्यादिप्रदशुभः विजयी स्थितिलीलाभिरच्युतो विजयप्रदः स्वसामर्थ्यप्रदो भक्तकीर्तिहेतुरधोक्षजः प्रियव्रतप्रियस्वामी स्वेच्छावादविशारदः संज्ञगम्यः स्वप्रकाशः सर्वसङ्गविवर्जितः इच्छायै च समर्यादस्त्यागमात्रोपलम्भनः
अचिन्त्यकार्यकर्ता च तर्कागोचरकार्यकृत् शृङ्गाररसमर्यादा आग्नेयद्ररसभाजनम् नाभीष्टपूरकः कर्म मर्यादा दर्शनोत्सुकः सर्वरूपोद्भूततमो मर्यादा पुरुषोत्तमः सर्वरूपेषु सत्यात्मा कालसाक्षी शशिप्रभः मेरुदेवी व्रतफलमृषभो भगलक्षणः जगत्सन्तर्पको मेघरूपी देवेन्द्रदर्पः जयन्ती पतिरत्यन्तप्रमाणा शेषलौकिकः शतधान्यस्तभूतात्मा शतानन्दो गुणप्रसूः वैष्णवोत्पादनपरः सर्वधर्मोपदेशकः परहंसक्रिया गोप्ता योगचर्या प्रदर्शकः चतुर्थाश्रमनिर्णेता सदानन्दशरीरवान् प्रदर्शितान्यधर्मश्च भरतः स्वाम्यपारकृत् यथावत्कर्मकर्ता च सङ्गानिष्टप्रदर्शकः आवश्यकपुनर्जन्म कर्ममार्गप्रदर्शकः यज्ञरूपमृगशान्तः सहिष्णुः सत्पराक्रमः रहुगणगतिज्ञश्च रहुगणविमोचकः भवाटवी तत्त्ववक्ता बहिर्मुखहिते रतः गयस्वामी स्थानवंशकर्ता स्थानविभेदकृत् पुरुषावयवो भूमिविशेषविनिरूपकः जम्बूद्वीपपतिर्मेरुनाभिपद्मरुहाश्रयः नानाविभूतिलीलाढ्यो गङ्गोत्पत्तिनिदानकृत् गङ्गामाहात्म्यहेतुश्च गङ्गारूपोऽतिगूढकृत् वैकुण्ठदेहहेत्वम्बुजन्मकृत् सर्वपावनः शिवस्वामी शिवोपास्यो गूढः सङ्कर्षणात्मकः स्थानरक्षार्थमत्स्यादिरूपः सर्वैकपूजितः उपास्य नानारूपात्मा ज्योतिरूपो गतिप्रदः सूर्यनारायणो वेदकान्तिरुज्ज्वलवेषधृक् हंसोऽन्तरिक्षगमनः सर्वप्रसवकारणम् आनन्दकर्ता वसुधो बुधो वाक्पतिरुज्ज्वलः कालात्मा कालकालश्च कालच्छेदकृदुत्तमः शिशुमारः सर्वमूर्तिराधिदैविकरूपधृक् अनन्तसुखभोगाढ्यो विवरैश्वर्यभाजनम् सङ्कर्षणो दैत्यपतिः सर्वाधारो बृहद्वपुः अनन्तनरकच्छेदी स्मृतिमात्रार्तिनाशनः सर्वानुग्रहकर्ता च मर्यादाभिन्नशास्त्रकृत् षष्ठस्कन्धीयनामानि पोषण पुष्टिलीला कालान्तकभयच्छेदी नाम सामर्थ्यरूपधृक्
उद्धारानर्हगोप्त्रात्मा नामादिप्रेरकोत्तमः अजामिलमहादुष्टमोचको घविमोचकः धर्मवक्ता क्लिष्टवक्ता विष्णुधर्मस्वरूपधृक् सन्मार्गप्रेरको धर्ता त्यागहेतुरधोक्षजः वैकुण्ठपुरनेता च दाससंवृद्धिकारकः दक्षप्रसादक्रुद्धं स गुह्यस्तुतिविभावनः स्वाभिप्रायप्रवक्ता च मुक्तजीवप्रसूतिकृत् नारदप्रेरणात्मा च हर्यश्वब्रह्मभावनः शबलाश्वहितो गूढवाक्यार्थज्ञापनक्षमः गूढार्थज्ञापनः सर्वमोक्षानन्दप्रतिष्ठितः पुष्टिप्ररोहहेतुश्च दासैकज्ञातरुद्गतः शान्तिकर्ता सुहितकृत् स्त्रीप्रसूः सर्वकामधुक् पुष्टिवंशप्रणेता च विश्वरूपेष्टदेवता कवचात्मा पालनात्मा वर्मोपचितिकारणम् विश्वरूपशिरश्छेदी त्वाष्ट्रयज्ञविनाशकः वृत्रस्वामी वृत्रगम्यो वृत्रव्रतपरायणः वृत्रकीर्तिर्वृत्रमोक्षो मघवत्प्राणरक्षकः अश्वमेधहविर्भोक्ता देवेन्द्रामीव नाशकः संसारमोचकश्चित्रकेतुबोधनतत्परः मन्त्रसिद्धिस्सिद्धिहेतुः सुसिद्धिफलदायकः महादेवतिरस्कर्ता भक्तपूर्वार्थनाशकः देवब्राह्मणविद्वेष वैमुख्यज्ञापकः शिवः आदित्यो दैत्यराजश्च मरुत्पतिरचिन्त्यकृत् सप्तमस्कन्धीयनामानि ऊतिलीला मरुतां भेदकस्त्राता व्रतात्मा पुंप्रसूतिकृत् कर्मात्मा वासनात्मा च ऊतिलीलापरायणः समदैत्यसुरस्वात्मा वैषम्यज्ञानसंश्रयः देहाद्युपाधिरहितः सर्वज्ञः सर्वहेतुविद् ब्रह्मवाक्स्थापनपरस्वजन्मावधिकार्यकृत् सदसद्वासनाहेतुस्त्रिसत्यो भक्तमोचकः हिरण्यकशिपुद्वेषी प्रविष्टात्मातिभीषणः शान्तिज्ञानादिहेतुश्च प्रह्लादोत्पत्तिकारणम् दैत्यसिद्धान्तसद्भक्ता तपस्सार उदारधीः दैत्यहेतुप्रकटनो भक्तिचिह्नप्रकाशकः सद्वेषहेतुस्सद्वेषवासनात्मा निरन्तरः नैष्ठुर्यसीमा प्रह्लादवत्सलः सङ्गदोषः
महानुभावस्साकारः सर्वाकारः प्रमाणभूः स्तम्भप्रसूतिर्नृहरिर्नृसिंहो भीमविक्रमः विकटास्यो ललज्जिह्वो नखशस्त्रो जवोत्कटः हिरण्यकशिपुच्छेदी क्रूरदैत्यविनाशकः सिंहासनस्थः क्रोधात्मा लक्ष्मीभयविवर्धनः ब्रह्माद्यत्यन्तभयभूरपूर्वाचिन्त्यरूपधृक् भक्तैकशान्तहृदयो भक्तस्तुत्यः स्तुतिप्रियः भक्ताङ्गलेहनोद्धूतक्रोधपुञ्जः प्रशान्तधीः स्मृतिमात्रभयत्राता ब्रह्मबुद्धिप्रदायकः गोरूपधार्यमृतपाः शिवकीर्तिविवर्धनः धर्मात्मा सर्वकर्मात्मा विशेषात्मा श्रमप्रभुः संसारमग्नस्त्वोद्धर्ता सन्मार्गाखिलतत्त्ववाक्। अष्टमस्कन्धीयनामानि मन्वन्तरलीला। आचारात्मा सदाचारो मन्वन्तरविभावनः स्मृत्याशेषाशुभहरो गजेन्द्रस्मृतिकारणम् जातिस्मरणहेत्वैकपूजा भक्तिस्वरूपदः यज्ञो भयान्मनुत्राता विभुर्ब्रह्मव्रताश्रयः सत्यसेनो दुष्टघाती हरिर्गजविमोचकः वैकुण्ठो लोककर्ता च जितोऽमृतकारणम् उरुक्रमो भूमिहर्ता सार्वभौमो बलिप्रियः विभुः सर्वहितैकात्मा विश्वक्सेनः शिवप्रियः धर्मसेतुर्लोकधृतिः सुधर्मान्तरपालकः उपहर्ता योगपतिर्बृहद्भानुः क्रियापतिः चतुर्दशप्रमाणात्मा धर्मो मन्वादिबोधकः लक्ष्मीभोगैकनिलयो देवमन्त्रप्रदायकः दैत्यव्यामोहकः साक्षात् गरुडस्कन्धसंश्रयः लीलामन्दरधारी च दैत्यवासुकिपूजितः समुद्रोन्मथनायत्तो विघ्नकर्ता स्ववाक्यकृत् आदिकूर्मः पवित्रात्मा मन्दराघर्षणोत्सुकः श्वासैजदब्धिवार्वीचिकल्पान्तावधिकार्यकृत् चतुर्दशमहारत्नो लक्ष्मीसौभाग्यवर्धनः धन्वन्तरिसुधाहस्तो यज्ञभोक्तार्तिनाशनः आयुर्वेदप्रणीता च देवदैत्याखिलार्चितः बुद्धिव्यामोहको देवकार्यसाधनतत्परः स्त्रीरूपो मायया वक्ता दैत्यान्तःकरणप्रियः
पायितामृतदेवांशो युद्धहेतुस्मृतिप्रदः सुमालिमालिवधकृन्माल्यवत्प्राणहारकः कालनेमिशिरश्छेदी दैत्ययज्ञविनाशकः इन्द्रसामर्थ्यदाता च दैत्यशेषस्थितिप्रियः शिवव्यामोहको मायी भृगुमन्त्रस्वशक्तिदः बलिजीवनकर्ता च स्वर्गहेतुर्व्रतार्चितः आदित्यानन्दकर्ता च कश्यपादितिसम्भवः उपेन्द्र इन्द्रावरजो वामनब्रह्मरूपधृक् ब्रह्मादिसेवितवपुर्यज्ञपावनतत्परः याञ्चोपदेशकर्ता च ज्ञापिता शेषसंस्थितिः सत्यार्थप्रेरकः सर्वहर्ता गर्वविनाशकः त्रिविक्रमस्त्रिलोकात्मा विश्वमूर्तिः पृथुश्रवाः पाशबद्धबलिः सर्वदैत्यपक्षोपमर्दकः सुतलस्थापितबलिः स्वर्गाधिकसुखप्रदः कर्मसम्पूर्तिकर्ता च स्वर्गसंस्थापितामरः ज्ञातत्रिविधधर्मात्मा महामीनोऽब्धिसंश्रयः सत्यव्रतप्रियो गोप्ता मत्स्यमूर्तिधृतश्रुतिः शृङ्गबद्धधृतक्षोणिः सर्वार्थज्ञापको गुरुः। नवमस्कन्धीयनामानि ईशानुकथालीला ईशसेवकलीलात्मा सूर्यवंशप्रवर्तकः सोमवंशोद्भवकरो मनुपुत्रगतिप्रदः अम्बरीषप्रियः साधुर्दुर्वासा गर्वनाशकः ब्रह्मशापोपसंहर्ता भक्तकीर्तिविवर्धनः इक्ष्वाकुवंशजनकः सगराद्यखिलार्थदः भगीरथमहायत्नो गङ्गाधौताङ्घ्रिपङ्कजः ब्रह्मस्वामी शिवस्वामी सगरात्मजमुक्तिदः खट्वाङ्गमोक्षहेतुश्च रघुवंशविवर्धनः रघुनाथो रामचन्द्रो रामभद्रो रघुप्रियः अनन्तकीर्तिः पुण्यात्मा पुण्यश्लोकैकभास्करः कोशलेन्द्रः प्रमाणात्मा सेव्यो दशरथात्मजः लक्ष्मणो भरतश्चैव शत्रुघ्नो व्यूहविग्रहः विश्वामित्रप्रियो दान्तस्ताटकावधमोक्षदः वायव्यास्त्राब्धिनिक्षिप्तमारीचश्च सुबाहुः वृषध्वजधनुर्भङ्गप्राप्तसीतामहोत्सवः सीतापतिर्भृगुपतिर्गर्वपर्वतनाशकः अयोध्यास्थमहाभोगयुक्तलक्ष्मीविनोदवान् कैकेयी वाक्यकर्ता च पितृवाक्परिपालकः वैराग्यबोधको नन्यसात्विकस्थानबोधकः अहल्या दुःखहारी च गुहस्वामी स लक्ष्मणः
चित्रकूटप्रियस्थानो दण्डकारण्यपावनः शरभङ्गसुतीक्ष्णादिपूजितोऽगस्त्यभाग्यभूः ऋषिसम्प्रार्थितकृतिर्विराधवधपण्डितः छिन्नशूर्पणखानासक्खरदूषणघातकः एकबाणहतानेकसहस्रबलराक्षसः मारीचघाती नियतसीतासम्बन्धशोभनः सीतावियोगव्यग्रश्च जटायुवधमोक्षदः शबरीपूजितो भक्तहनुमत्प्रमुखावृतः दुन्दुभ्यस्थिप्रहरणः सप्तसालविभेदनः सुग्रीवराज्यदो वालिघाती सागरशोषणः सेतुबन्धनकर्ता च विभीषणहितप्रदः रावणादिशिरश्छेदी राक्षसाघौघनाशकः सीताभयप्रदाता च पुष्पकागमनोत्सुकः अयोध्यापतिरत्यन्त सर्वलोकसुखप्रदः मथुरापुरनिर्माता सुकृतज्ञस्वरूपदः जनकज्ञानगम्यश्च ऐलान्तः प्रकटश्रुतिः हैहयान्तकरो रामो दुष्टक्षत्रविनाशकः सोमवंशहितैकात्मा यदुवंशविवर्धनः। दशमस्कन्धीय पूर्वार्धनामानि निरोधलीला। परब्रह्मावतरणः केशवः क्लेशनाशनः भूमिभारावतरणो भक्तार्थाखिलमानसः सर्वभक्तनिरोधात्मा लीलानन्तनिरोधकृत् भूमिष्ठपरमानन्दो देवकी शुद्धिकारणम् वसुदेवज्ञाननिष्ठ समजीवनिवारकः सर्ववैराग्यकरणस्वलीलाधारसाधकः मायाज्ञापनकर्ता च शेषसंहारसंवृतिः भक्तक्लेशपरिज्ञाता तन्निवारणतत्परः आविष्टवसुदेवांशो देवकी गर्भभूषणम् पूर्णतेजोमयः पूर्णः कंसादृश्यप्रतापवान् विवेकज्ञानदाता च ब्रह्माद्यखिलसंस्तुतः सत्यो जगत्कल्पतरुर्नानारूपविमोहनः भक्तिमार्गप्रतिष्ठाता विद्वन्मोहप्रवर्तकः मूलकालगुणद्रष्टा नयनानन्दभाजनम् वसुदेवसुखाभिश्च देवकीनयनामृतम् पितृमातृस्तुतः पूर्व सर्ववृत्तान्तबोधकः गोकुलागतिलीलाप्तवसुदेवकरस्थितिः सर्वेशत्वप्रकटनो मायाव्यत्ययकारकः ज्ञानमोहितदुष्टेशः प्रपञ्चास्मृतिकारणम् यशोदानन्दनो नन्दभाग्यभूगोकुलोत्सवः नन्दप्रियो नन्दसूनुर्यशोदायास्तनन्दयः
पूतनासुपयः पाता मुग्धभावातिसुन्दरः सुन्दरीहृदयानन्दो गोपीमन्त्राभिमन्त्रितः गोपालाश्चर्यरसकृच्छकटासुरखण्डनः नन्दव्रजजनानन्दी नन्दभाग्यमहोदयः तृणावर्तवधोत्साहो यशोदाज्ञानविग्रहः बलभद्रप्रियः कृष्णः सङ्कर्षणसहायवान् रामानुजो वासुदेवो गोष्ठाङ्गणगतिप्रियः किङ्किणीरवभावज्ञो वत्सपुच्छावलम्बनः नवनीतप्रियो गोपीमोहसंसारनाशकः गोपबालकभावज्ञश्चौर्यविद्याविशारदः मृत्स्नाभक्षणलीलास्य महात्म्यज्ञानदायकः धराद्रोणप्रीतिकर्ता दधिभाण्डविभेदनः दामोदरो भक्तवश्यो यमलार्जुनभञ्जनः बृहद्वनमहाश्चर्यो वृन्दावनगतिप्रियः वत्सघाती बालकेलिर्बकासुरनिषूदनः अरण्यभोक्ताप्यथवा बाललीलापरायणः प्रोत्साहजनकश्चैव मघासुरनिषूदनः व्यालमोक्षप्रदः पुष्टो ब्रह्ममोहप्रवर्धनः अनन्तमूर्तिः सर्वात्मा जङ्गमस्थावराकृतिः ब्रह्ममोहनकर्ता च स्तुत्य आत्मा सदा प्रियः पौगण्डलीलाभिरतिर्गोचारणपरायणः वृन्दावनलतागुल्म वृक्षरूपनिरूपकः नादब्रह्मप्रकटनो वयः प्रतिकृतिस्वनः बर्हि नृत्यानुकरणो गोपालानुकृतिस्वनः सदाचारप्रतिष्ठाता बलश्रमनिराकृतिः तरुमूलकृताशेषतल्पशायी सखिस्तुतः गोपालसेवितपदश्रीलालितपदाम्बुजः गोपसम्प्रार्थितफलादाननाशितधेनुकः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दृष्टिसञ्जीविताशेष गोपिकाप्रियः लीलासम्पीतदावाग्निः प्रलम्बवधपण्डितः दावाग्न्यावृतगोपालदृष्ट्याच्छादनवह्निपः वर्षाशरद्बिभेतिश्रीर्गोपिकामप्रबोधकः गोपीरत्नस्तुताशेषवेणुवाद्यविशारदः कात्यायनीव्रतव्याज सर्वभावाश्रिताङ्गनः सत्सङ्गतिस्तुतिव्याजस्तुतवृन्दावनाङ्घ्रिपः गोपक्षुच्छान्तिसौव्याज विप्रभार्या प्रसादकृत्
हेतुप्राप्तेन्द्रियागस्वकार्यगोऽसवबोधकः शैलरूपकृताशेषरसभोगसुखावहः लीलागोवर्धनोद्धार पालितस्वव्रजप्रियः गोपस्वच्छन्दलीलार्थ गर्गवाक्यार्थबोधकः इन्द्रधेनुस्तुतिप्राप्त गोविन्देन्द्राभिधानवान् व्रतादिधर्मसंसक्त नन्दक्लेशविनाशकः नन्दादिगोपमात्रेष्ट वैकुण्ठगतिदायकः वेणुवादस्मरक्षोभ मत्तगोपीविमुक्तिदः सर्वभावप्राप्तगोपी सुखसंवर्धनक्षमः गोपीगर्वप्रणाशार्थ तिरोधानसुखप्रदः कृष्णभावव्याप्तविश्वगोपीभावितवेषधृक् राधाविशेषसम्भोगप्राप्तदोषनिवारकः परमप्रीतिसङ्गीतसर्वाद्भुतमहागुणः मानापनोदनाक्रन्द गोपीदृष्टिमहोत्सवः गोपिकाव्याप्तसर्वाङ्गस्त्रीसम्भाषा विशारदः रासोत्सवमहासौख्य गोपीसम्भोगसागरः जलस्थलरतिव्याप्त गोपदृष्ट्याभिपूजितः शास्त्रानपेक्षकामैक मुक्तिद्वारविवर्धनः सुदर्शनमहासर्पग्रस्तनन्दविमोचकः गीतमोहितगोपीदृक् शङ्खचूडविनाशकः गुणसङ्गीतसन्तुष्टिर्गोपी संसारविस्मृतिः अरिष्टमथनो दैत्यबुद्धिव्यामोहकारकः केशिघाती नारदेष्टो व्योमासुरविनाशकः अक्रूरभक्तिसम्राद्ध पादरेणुमहानिधिः रथावरोहशुद्धात्मा गोपीमानसहारकः रदसन्दर्शिताशेष वैकुण्ठाक्रूरसंस्तुतः मथुरागमनोत्साहो मथुराभाग्यभाजनम् मथुरानगरी शोभा दर्शनोत्सुकमानसः दुष्टरैजकघाती च वायकार्चितविग्रहः वस्त्रमालासु शोभाङ्गकुब्जालेपनभूषितः कुब्जासुरूपकर्ता च कुब्जारतिवरप्रदः प्रसादरूपसन्तुष्टो हरकोदण्डखण्डनः शकलाहतकंसाप्तधनुरक्षकसैनिकः जाग्रत्स्वप्नभयव्याप्त मृत्युलक्षणबोधकः मथुरामल्ल ओजस्वी मल्लयुद्धविशारदः सद्यः कुवलयापीडघाती चाणूरमर्दनः
लीलाहतमहामल्लशलतोषलघातकः कंसान्तको जितामित्रो वसुदेवविमोचकः ज्ञाततत्त्वपितृज्ञानमोहनामृतवाङ्मयः उग्रसेनप्रतिष्ठाता यादवाधिविनाशकः नन्दादिसान्त्वनकरो ब्रह्मचर्यव्रते स्थितः गुरुशुश्रूषणपरो विद्यापारमितेश्वरः सान्दीपनिमृतापत्यदाता कालान्तकादिजित् गोकुलाश्वासनपरो यशोदानन्दपोषकः गोपिकाविरहव्याजमनोगतिरतिप्रदः समोद्धवभ्रमरवा गोपिकामोहनाशकः कुब्जारतिप्रदो क्रूरपवित्रीकृतभूगृहः पृथा दुःखप्रणीता च पाण्डवानां सुखप्रदः। दशमस्कन्धोत्तरार्धनामानि निरोधलीला। जरासन्धसमानीतसैन्यघातविचारकः यवनव्याप्तमथुरा जनदत्तकुशस्थलिः द्वारकाद्भुतनिर्माणविस्मापितसुरासुरः मनुष्यमात्रभोगार्थ भूम्यानीतेन्द्रवैभवः यवनव्याप्तमथुरा निर्गमानन्दविग्रहः मुचुकुन्दमहाबोध यवनप्राणदर्पः मुचुकुन्दस्तुताशेषगुणकर्ममहोदयः फलप्रदानसन्तुष्टिर्जन्मान्तरितमोक्षदः शिवब्राह्मणवाक्याप्तजयभीतिविभावनः प्रवर्षणप्रार्थिताग्निदानपुण्यमहोत्सवः रुक्मिणीरमणः कामपिता प्रद्युम्नभावनः स्यमन्तकमणिव्याजप्राप्तजाम्बवतीपतिः सत्यभामा प्राणपतिः कालिन्दीरतिवर्धनः मित्रविन्दापतिः सत्यापतिर्वृषनिषूदनः भद्रावाञ्छितभर्ता च लक्ष्मणावरणक्षमः इन्द्रादिप्रार्थितवधनरकासुरसूदनः मुरारिः पीठहन्ता च ताम्रादिप्राणहारकः षोडशस्त्रीसहस्रेशश्छत्रकुण्डलदानकृत् पारिजातापहरणो देवेन्द्रमदनाशकः रुक्मिणी समसर्वस्त्री साध्यभोगरतिप्रदः रुक्मिणी परिहासोक्तिवाक्तिरोधानकारकः पुत्रपौत्रमहाभाग्य गृहधर्मप्रवर्तकः शम्बरान्तकसत्पुत्र विवाहहतरुक्मिकः उषापरुतपौत्रश्रीर्बाणबाहुनिवारकः शीतज्वरभयव्याप्तज्वरसंस्तुतषड्गुणः शङ्करप्रतियोद्धा च द्वन्द्वयुद्धविशारदः
नृगपापप्रभीता च ब्रह्मस्वगुणदोषदृक् विष्णुभक्तिविरोधैकब्रह्मस्व विनिवारकः बलभद्राहितगुणो गोकुलप्रीतिदायकः गोपीस्नेहैकनिलयो गोपीप्राणस्थितिप्रदः वाक्यातिगामी यमुनाहलाकर्षणवैभवः पौण्ड्रकत्याजितस्पर्धक् काशीराजविभेदनः काशीनिदाहकरणः शिवभस्मप्रदायकः द्विविधप्राणघाती च कौरवाखर्वगर्वनुत् लाङ्गलाकृष्टनगरी संविघ्नाखिलनागरः प्रपन्नाभयदः साम्ब प्राप्तसन्मानभाजनम् नारदान्विष्टचरणो भक्तिविक्षेपनाशकः सदाचारैकनिलयः सुधर्माध्यासितासनः जरासन्धावरुद्धेन विज्ञापितनिजक्लमः मन्त्र्युद्धवादिवाक्योक्तप्रकारैकपरायणः राजसूयादिमखकृत्सम्प्रार्थितसहायकृत् इन्द्रप्रस्थप्रयाणार्थ महत्संहारसंभृतिः जरासन्धवधव्याजमोचिताशेषभूमिपः सन्मार्गबोधको यज्ञक्षितिवारणतत्परः शिशुपालहतिव्याज जयशापविमोचकः दुर्योधनाभिमानाब्धि शोषबाणवृकोदरः महादेववरप्राप्त पुरुषाल्वविनाशकः दन्तवक्त्रवधव्याज विजयाघौघनाशकः विदूरथप्राणहर्ता न्यस्तशस्त्रास्त्रविग्रहः उपधर्मविलिप्ताङ्गसूतघाती वरप्रदः बल्वलप्राणहरणपालितर्षिश्रुतिक्रियः सर्वतीर्थाघनाशार्थतीर्थयात्राविशारदः ज्ञानक्रियाविभेदेष्टफलसाधनतत्परः सारथ्यादिक्रियाकर्ता भक्तवश्यत्वबोधकः सुदामारङ्कभार्यार्थभूम्यानीतेन्द्रवैभवः रविग्रहनिमित्ताप्तकुरुक्षेत्रैकपावनः नृपगोपीसमस्तस्त्रीपावनार्थाखिलक्रियः ऋषिमार्गप्रतिष्ठाता वसुदेवमखक्रियः वसुदेवज्ञानदाता देवकीपुत्रदायकः अर्जुनस्त्रीप्रदाता च बहुलाश्वस्वरूपदः श्रुतदेवेष्टदाता च सर्वश्रुतिनिरूपितः वृकग्रस्तशिवत्राता नानावाक्यविशारदः महादेवाद्यतिश्रेष्ठो भक्तिलक्षणनिर्णयः नरगर्वविनाशार्थऋतब्राह्मणबालकः
लोकालोकपरस्थानस्थितबालकदायकः द्वारकास्थमहाभोगनानास्त्रीरतिवर्धनः मनस्तिरोधानकृतव्यग्रस्त्रीचित्तभावितः। 11 स्कन्धीयनामानि मुक्तिलीला। मुक्तिलीला विहरणो मौसलव्याजसंहृतिः श्रीभागवतधर्मादिबोधको भक्तिनीतिकृत् उद्धवज्ञानदाता च पञ्चविंशतिधा गुरुः आचारमुक्तिभक्त्यादिवक्ता शब्दोद्भवस्थितिः हंसो धर्मप्रवक्ता च सनकाद्युपदेशकृत् भक्तिसाधनवक्ता च योगसिद्धिप्रदायकः नानाविभूतिवक्ता च शुद्धधर्मावबोधकः मार्गत्रयविभेदात्मा नानाशङ्कानिवारकः भिक्षुगीताप्रवक्ता च शुद्धसाङ्ख्यप्रवर्तकः मनोगुणविशेषात्मा ज्ञापकोक्तपुरूरवाः पूजाविधिप्रवक्ता च सर्वसिद्धान्तबोधकः लघुस्वमार्गवक्ता च स्वस्थानगतिबोधकः यादवाङ्गोपसंहर्ता सर्वाश्चर्यगतिक्रियः। 12 स्कन्धीयनामानि आश्रयलीला। कालाधर्मविभेदार्थवर्णनाशनतत्परः बुद्धो गुप्तार्थवक्ता च नानाशास्त्रविधायकः नष्टधर्ममनुष्यादिलक्षणज्ञापनोत्सुकः आश्रयैकगतिज्ञाता कल्किकलिमलापः शास्त्रवैराग्यसम्बोधो नानाप्रलयबोधकः विशेषतः शुकव्याजपरीक्षिज्ञानबोधकः शुकेष्टगतिरूपात्मा परीक्षिद्देहमोक्षदः शब्दरूपो नादरूपो वेदरूपो विभेदनः व्यासशाखाप्रवक्ता च पुराणार्थप्रवर्तकः मार्कण्डेयप्रसन्नात्मा वटपत्रपुटेशयः मायाव्याप्तमहामोहदुःखशान्तिप्रवर्तकः महादेवस्वरूपश्च भक्तिदाता आदित्यान्तर्गतः कालो 12 सुपूजितः श्रीभागवतरूपश्च सर्वार्थफलदायकः अथ माहात्म्यम् इतीदं कीर्तनीयस्य हरेर्नामसहस्रकम् 75विस्तीर्णं पुराणान्तरभाषितम् य एतत्प्रातरुत्थाय श्रद्धावान् सुसमाहितः जपेदर्थाहितमतिः स गोविन्दपदं व्रजेत् सर्वधर्मविनिर्मुक्तः सर्वसाधनवर्जितः
एतद्धारणमात्रेण कृष्णस्य पदवीव्रजेत् हर्यावेशितचित्तेन श्रीभागवतसागरात् समुद्धुतानि नामानि चिन्तामणिनिभानि कण्ठस्थितान्यर्थदीप्त्या बाधन्ते ज्ञानजन्तमः भक्तिं श्रीकृष्णदेवस्य साधयन्ति विनिश्चितम् किं बहूक्तेन भगवान् नामभिस्तुतषड्गुणः आत्मभावन्नयत्याशु भक्ति च कुरुते दृढाम् यः कृष्णभक्तिमिह वाञ्छति साधनौघैर्नामानि भासुरयशांसि जपेत् स नित्यम् तं वै हरिस्वपुरुषं कुरुतेति शीघ्र मात्मार्पणं समधिगच्छति भावतुष्टः श्रीकृष्ण कृष्ण सख वृष्णिवृषावनिदृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोपवनिताव्रज भृत्यगीत तीर्थश्रवश्रवणमङ्गल पाहि भृत्यान् इति श्रीभागवतसारसमुच्चये वैश्वानरोक्तं श्रीवल्लभाचार्यविरचितं श्रीपुरुषोत्तमसहस्रनामस्तोत्रं सम्पूर्णम् ॐ सर्वं